Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Dvitiyam Dasakam, that is, form of the Lord. Surya Spardhi Kiritam Udva Tilaka Prodbhasi Phalantaram Karunya Kulanetram Adraha Sitolasam Sunasaputam Gandodhyanmakarabha Kundalayugam Kantojvalat Kaustubham Twadrupam Vanamalya Hara Patala Srivatsa Deepram Bhaje. Surya Spardhi Kiritam Udva Tilaka Prodbhasi Phalantaram Karunya Kulanetram Adraha Sitolasam Sunasaputam Gandodhyanmakarabha Kundalayugam Kantojvalat Kaustubham Twadrupam Vanamalya Hara Patala Srivatsa Deepram Bhaje. Surya Spardhi Kiritam Udvatilaka Prodbhasi Phalantaram Karunya Kulanetram Adraha Sitolasam Sunasaputam Gandodhyanmakarabha Kundalayugam Kantojvalat Kaustubham Twadrupam Vanamalya Patala Srivatsadipram Bhaje. Keyurangada Kankanotama Maha Ratnanguliyankitha Srimadbhahu Chatushka Sangata Gada Shankari Pankeruham Kanchit Kanchana Kanchi Lanchita Lasat Pītāmbarālambinim Ālambe Vimalambujat Yutipadam Mūtim Tava Ārtichidam. Keyurangada Kankanotama Maha Ratnanguliyankitha Srimadbhahu Chatushka Sangata Gada Shankari Pankeruham Kanchit Kanchana Kanchi Lanchita Lasat Pītāmbarālambinim Ālambe Vimalambujat Yutipadam Mūtim Tava Ārtichidam. Keyurangada Kankanotama Maharatnanguliyankitha Srimadbhahu Chatushka Sangata Gada Shankari Pankeruham Kanchit Kanchana Kanchilanchita Lasat Pītāmbarālambinim
आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तव आतिच्चिदम् यत्त्रैलोक्यमहीय सोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवने न कस्य कुतुकं पुष्णाति विष्णो विभो यत्त्रैलोक्यमहीय सोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवने न कस्य कुतुकं पुष्णाति विष्णो विभो यत्त्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपम् आश्चर्यतोऽपि आश्चर्यं भुवने न कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृक् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याः भत कष्टम् अच्युत विभो त्वद्रूप मानोज्ञक प्रेमस्थैर्यमयात् अचापल बलात् चापल्यवार्ता उदभूत् तत्तादृक् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याः भत कष्टम् अच्युत विभो त्वद्रूप मानोज्ञक प्रेमस्थैर्यमयात् अचापल बलात् चापल्यवार्ता उदभूत् तत्तादृक् मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याः बत कष्टम् अच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयात् अचापलबलात् चापल्यवार्ता उदभूत् लक्ष्मीः तावक रामणीयक ऋतैव इयं परेषु अस्तिरेति अस्मिन् अन्यदपि प्रमाणम् अधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुसाराः
कीर्तन रसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्ताधरा लक्ष्मीः तावक रामणीयक ऋतैव इयं परेषु अस्तिरेति अस्मिन् अन्यदपि प्रमाणम् अधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यान गुणानुकीर्तन रसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्ताधरा लक्ष्मीः तावकरामणीयकहृतैव इयं परेषु अस्तिरेति अस्मिन् अन्यदपि प्रमाणम् अधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयित प्रस्ताव दत्ताधरा यदक्षर पदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue.
If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.